सिद्धांत गोचरं तमगोचरं गोविंदं परमानंदं सद्गुरुं प्रणतोस्म्यहम्। एतं मंगल श्लोकं वयं किंचित् दृष्टवन्तः। यथा सारवती फले फलरसः अवशिष्टः भवति, पुनः पुनः रसं स्वीकर्तुं वयं फलं निष्पीडयामः, तथा श्लोकतः अपि अर्थस्य पुष्टियुक्तत्वात् वयं दोहनं कृत्वा इतोपि अर्थं चिन्तयामः, अर्थस्य मननं कुर्मः। यावत् अधिकम् अधिकं वयं मननं कुर्मः तावत् अस्माकं स्पष्टता भवति। एतत् ज्ञानं यदस्ति तत् ज्ञानं परम्परया गुरोः समीपतः शिष्यस्य पुनः तस्य शिष्यस्य इति यद् आगच्छति तत् ज्ञानं सः आचार्यः वर्बलैज् कृत्वा कम्युनिकेट् कृत्वा स्वशिष्येभ्यः ददाति। तदेव एतद् ग्रन्थरूपेण आदिशङ्करः करोति। शिष्यः अपि तत् शृणोति, श्रुत्वा तत् स्वाधीनं करोति। यावत्पर्यन्तं ज्ञानम् आचार्याधीनमस्ति तावत्पर्यन्तं तत् शिष्याधीनं न भवति। यदा सः अर्थं श्रुत्वा मननं कृत्वा तदधीनं करोति तदा तत् ज्ञानं तदीयं भवति, तदा एव आचार्येण कृतं सम्प्रेषणमपि कम्युनिकेशन् अपि पूर्णं भवति, लक्ष्यं साधितम् इति वयं वक्तुं शक्नुमः। प्रथमे श्लोके आदिशङ्कराचार्यः गोविन्दभगवत्पादस्य स्तुतिं करोति। तत् प्रतिपाद्य ब्रह्मणः बोधकरूपेण एषः श्लोकः शङ्कराचार्येण विरचितः अस्ति। पूर्वं वयं तदेव किञ्चित् दृष्टवन्तः। ज्ञानम् इति यदस्ति तद् ज्ञानं कथं प्राप्तव्यम् इति अस्माकं शास्त्रेषु पद्धतिं वदन्ति। भगवान् कृष्णः अपि गीतायां वदति तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः इति। प्रणिपातपुरःसरं यदि भवान् गत्वा आचार्यस्य गुरोः पुरतः तिष्ठति तर्हि ज्ञानिनः ज्ञानोपदेशं कुर्वन्ति प्रणिपातेन, प्रणिपातं कृत्वा, नमनं कृत्वा। इत्युक्ते नमनं कृत्वा इत्युक्ते दास्यत्वं न, तत् यस्य सन्निधौ अस्माकं मनः स्वस्य कूर्दनं त्यक्त्वा शान्तिं प्राप्नोति, लयं प्राप्नोति, सः सन्निधिः एव अस्माकं गुरुः इति वयम् अवगच्छामः। अतः वास्तविकतया प्रणिपातः हृदये भवति, तत् सन्निधिगमने वयम् अवगच्छामः। अतः अपि एतस्य श्लोकस्य अर्थम् एवं चिन्तयितुं शक्नुमः, गुरुं प्रणिपातेन विद्धि। गुरुं भवान् जानातु, कथं भवतः प्रणिपातेन भवान् ज्ञातुं शक्नोति। यत्र गमने अस्माकम् अहङ्कारः लयं प्राप्नोति, सः सन्निधिः गुरुः। शैवसिद्धान्ते
मलत्रयम् इति वदन्ति, अहंकारमलं, कर्ममलं, मायामलं इति वदन्ति। तत्र वदन्तः ते विवृण्वन्ति एषः अहंकारः कदापि स्वयं न गच्छति, अस्मिन् गणे अहमेकः एव अत्यन्तं विनीतः अस्मि इति वदति चेत् तद् कथं भवति? अहंकारः एव भवति। स एव अहंकारः कर्ममलं, मायामलं, आणवमलम्, अहंकारमलम् इति वेदान्ते स्थूलशरीरं, सूक्ष्मशरीरं, कारणशरीरं इति शरीरत्रयसम्बद्धम् अस्ति। कर्माणि स्थूलशरीरे भवन्ति, स्थूलशरीरसम्बद्धानि भवन्ति कर्माणि, कामः, क्रोधः, लोभः, माया इत्यादिकं सर्वं सूक्ष्मशरीरे भवति। अहंकारः कारणशरीरसम्बद्धः अस्ति, अतीव सूक्ष्मः, सट्लर्मोस्ति इति वयं वदामः। स्थूलापेक्षया सूक्ष्मं, सूक्ष्मापेक्षया सूक्ष्मतरमस्ति कारणशरीरम्। अतः अहंकारः कारणशरीरसम्बद्धः अतीव सूक्ष्मः अस्ति। वयं चिन्तयामः अहंकारः गतः इति, पुनः सः उत्थाय फ्रेश् रूपेण तिष्ठति। कदापि अहंकारः, ईगो, स्वयं न गच्छति। कर्माणि वयं यानि कुर्मः तानि कर्माणि बाह्यरूपेण नियन्त्रितानि भवन्ति, किन्तु तानि कर्माणि यः करोति कर्ता, सः सर्वदा तिष्ठति एव। तादृशं तस्य दोषनिवृत्तिः कथं भवति? तदर्थमेव वदति ईश्वरकृपा, ग्रेस्, अरुल् इति वयं वदामः। ईश्वरस्य कृपया एव सः अहंकारः गच्छति। शंकराचार्यः विवेकचूडामणौ एतस्य कंटकम् इति वदति, भोक्तुर्गले कंटकवत् प्रविष्टं प्रतीतं। भोक्तुः गले यथा किञ्चित् कंटकं गत्वा तिष्ठति, तद्वत् एषः अहंकारः ज्ञानप्राप्तेः अवरोधं करोति, ब्लॉकेज रूपेण तिष्ठति। अतः गुरोः सन्निधौ एतस्य निर्मार्जनस्य प्रासेस आरम्भः भवति। कथं वयं जानीमः इत्युक्ते, यस्य सन्निधौ अस्माकं शान्तिः भवति, अस्माकं मनसः नृत्यं सर्वं समाप्तं भवति, सः सन्निधिः गुरुः इति वयं जानीमः। लोके पश्यतु, यत्किमपि कार्यं करणीयं चेत् अहंकारः आवश्यकः, अहंकारं विना वयं कार्यं साधयितुं न शक्नुमः। वर्गे प्रथमं स्थानं प्राप्तुम् अहंकारः आवश्यकः, अथवा निर्वाचने प्रथमं स्थानं प्राप्तुम् अहंकारः आवश्यकः। कोऽपि स्थानार्थी चिन्तयति वा, मम प्रतिस्पर्धी यः अस्ति सः जयं प्राप्नोतु इति? तादृशं कोऽपि न चिन्तयति, सर्वे चिन्तयन्ति मया प्रथमं स्थानं प्राप्तव्यं, मया जयः प्राप्तव्यः। कोऽपि न वदति एतस्य कृते वोट् करोतु इति, अपरः कोऽपि न वदति। अतः लोके द्वयमेव, अहं प्रथमं भवेयम् इति भावद्वयं सर्वेषां मनसि, सा इच्छा भवति। अतः एषा या इच्छा अस्ति, एषः यः आग्रहः सः, तथा स्वस्थता, शान्तिः इति भागः, एतत् उभयमपि सम्मिलितम् अग्रे कदापि न गच्छति, युगपद्वयोः गमनं न भवति। यत्र शान्तिः तत्र न स्वस्थता। कर्म इत्युक्ते तत्र अहंकारः, क्रोधः, लोभः, मात्सर्यम्, एतत् सर्वं भवत्येव। स्पर्धां विना यत्किमपि कर्तुं न शक्यते। ज्ञानविषये तु एवं न, भागवते अतः एव वदति, एतत् ज्ञानं कस्य कृते इत्युक्ते, निर्मत्सराणां सतां वेद्यम्।
यः निर्मत्सरः अस्ति यस्मात् मत्सरभावः निर्गतः सः निर्मत्सरः तादृशानां सज्जनानां वेद्यम् एतत् ज्ञानम्। अतएव भगवान् अपि गीतायां वदति प्रवक्ष्यामि अनसूयवे, भवान् अनसूयुः स्यात्, भवान् अनसूयकः स्यात्, यस्य मात्सर्यबुद्धिः कॉम्पिटिशन बुद्धि अथवा डिफरेंशिएशन अस्ति तस्मिन् जने सह जनः एतत् साधनास्थानं प्रति प्रवेष्टुं न शक्नोति। मात्सर्यबुद्धिः अस्ति चेत् स्वस्थता शान्तिः एतत् उभयमपि न भवति। तर्हि एतत् ज्ञानं भवति चेदपि लोकव्यवहारः तथा कथितः लोकव्यवहारः अपि न सम्भवति। तर्हि मम समाधानम् आवश्यकं चेत् कुत्र लभ्यते इत्युक्ते यः तत् प्राप्तवान् सः एव प्रष्टव्यः। विवेकचूडामणौ अग्रे शङ्कराचार्यः वक्ष्यति सः गुरुः कीदृशः भवति, ब्रह्मणि उपरतः शान्तः निरिन्धन इवानलः। सः ब्रह्मणि ब्रह्म जानाति इति मात्रं न, सः तत्र उपरतः उपरमणमस्ति तस्य, सः तत्र लीनः अस्ति, मग्नः अस्ति, शान्तः अस्ति, निरिन्धन इवानलः। अनलः इत्युक्ते अग्निः। यदि वयं गैस स्टव ज्वालयामः तत्र अग्निः भवति, तद् आफ् कुर्मः चेदपि भीतिः भवत्येव, कारणं सिलिण्डर् मध्ये अनिलकोषे यावत् पर्यन्तम् अनिलः अस्ति तावत् पर्यन्तं भयं भवति। यदि अनिलकोष एव रिक्तः तर्हि इन्धनं, तदेव निरिन्धनम् इन्धनशब्दः अस्ति। इन्धनमेव यदि न गतम्, इन्धनमेव यदि गतं तर्हि चिन्तायाः विषयः नास्ति। यथा तथा एषः आचार्यः अपि निरिन्धनः अनलः इव अस्ति। तादृशः गुरुः अज्ञानम् इति इन्धनम्, अज्ञानम् इति वासना तस्मात् गता। अहैतुक दया सिन्धुः बन्धुः आनमतां सताम्। दयायाः समुद्रः अस्ति सः, अहैतुक दया सिन्धुः, कामपि प्रतीक्षां विना, कमपि हेतुं विना सः कृपां करोति। एषः शिष्यः मह्यं फीस् ददाति इत्यादि प्रतीक्षा न, कामपि अपेक्षां विना, प्रतीक्षां विना सः उपकारं करोमि इति भावः, भावमपि विना सः पाठनं करोति। करुणा तस्य स्वभावः, कम्पाशन् तस्य स्वभावः अस्ति। अत एव वक्ष्यति अग्रे अयं स्वभावः स्वत एव यत्परश्रमापनोत प्रवणं महात्मनाम्। एषः तेषां स्वभावः अस्ति, ते अन्यथा भवितुं न शक्नुवन्ति, तेषां सः एव स्वभावः। ते वेदनामनुभवन्ति, अन्येषां वेदनां दृष्ट्वा ते वेदनाम् अनुभवन्ति, तां वेदनां दूरीकर्तुं ते तेषाम् अर्थिनां सेवायां रताः भवन्ति। तदेव इति सन् हैर् इण्टेलिजेन्स् किल, सा करुणा एव सतरति सा अन्यानपि तारयति इति गुरोः करुणायाः विषये वदन्ति। केचन जनाः उपरि आरोहणं कृत्वा येन सोपानेन आरूढवन्तः तत् सोपानम् अधः पातयन्ति, अन्ये आरोहणं न कुर्युः इति। तादृशं यतेन कुर्वन्ति, एतेषाम् इच्छा का भवति, यान् पेत्र इन्वं पेरुगयुवयगम् इति यथा वदन्ति, तथा एतेषां मनसि अपि सर्वे सुखिनः भवन्तु इति तेषाम् इच्छा भवति। वास्तविकतया सा तेषाम् इच्छा न, ईश्वरस्य करुणा तेषु आविर्भवति, तेषु सः आवेशः भवति। कथम् ईश्वरस्य करुणा तेषु आविर्भवति इति पश्यामः चेत्, शिशुः कश्चन गर्भे, मातुः गर्भे उदरे अस्ति, तं शिशुं कः रक्षति? यदा शिशुः उदरात् बहिरागच्छति तदा पोस्ट् नेटल् केर्, चैल्ड् केर् इति सर्वम् उक्त्वा शिशोः परिपालनाय सर्वं कार्यं कुर्वन्ति, किन्तु गर्भे विद्यमानं शिशुं कः रक्षति? किं माता
कूपी कूपी परिमितं वस्तु अंतः प्रेषयति वा पुष्टिदायकानि वस्तूनि चवनप्राशम् इत्यादिकं किम् अंतः प्रेषयति कः रक्षति यः बहिः आगतं शिशुं रक्षति सः एव अंतः अपि यदा आसीत् तदा रक्षति अतएव भगवतः शिवस्य विषये वदन्ति सः योगक्षेम धुरंधरः शिवानंद लहर्यां शिवस्य स्तुतिपरकम् एकं स्तोत्रम् आदि शंकराचार्यः रचितवान् योगक्षेम धुरंधरस्य सकल श्रेयः प्रतोद्योगिनः दृष्टा दृष्टमतोपदेशकृतिनः बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शंभो त्वं परमांतरंग इति मे चित्ते स्मराम्यन्वहम् हे शंभो त्वं परमांतरंगः मम परम अंतरंगः भवान् कीदृशः योगक्षेम धुरंधरः योगक्षेमं वहाम्यहम् इति यथा कृष्णः उक्तं तद्वत् भवानपि मम योगं क्षेमं च रक्षामि इति बद्धकटिः अस्ति दृढकङ्कणः अस्ति भवान् भवतः समीपे मया किं वक्तव्यमस्ति भवान् सर्वं जानाति किं वेदितव्यं मया मम रक्षणं भवान् कथं करोति मम पोषणं भवान् कथं करोति हे ईश्वर अहम् इञ्जिनियरिङ्ग् पठितवान् मम अग्रे उद्योगः कथं भवति उद्योगानन्तरं विवाहः कथं भवति मम जीवनं कथं भवेत् मम वेतनं यदि एकलक्षं प्रतिमासं नास्ति अहं कथं जीवामि एतादृशचिन्ताः कृत्वा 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 अहं किमर्थं श्रान्तः भवामि भवान् अस्ति मम रक्षकः भवान् अस्ति मम पालकः भवान् दयासमुद्रः अस्ति मया किं वक्तव्यं भवतः विषये एषा शक्तिः ईश्वरस्य करुणा गुरु जनेषु अपि कार्यं करोति ज्ञानिषु अपि एतदेव कार्यं करोति अतः लोकस्य दुःखानि सम्यक् आलोच्य कर्मभिः अस्य निवृत्तिः परिहारः वा न भवति इति सम्यक् ज्ञात्वा गुरोः समीपं गत्वा शिष्यः कथं तिष्ठति परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति अकृतः कृतेन तद्विज्ञानार्थं स गुरुमेव अभिगच्छेत् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठं कथं गत्वा गुरोः समीपं स्थातव्यम् परीक्ष्य लोकान् कर्मचितान् कर्मणा अहं यं लोकं चितवान् तत्सर्वं नश्वरम् एव एतेन अहं प्राप्तुं किमपि न शक्नोमि इति सम्यक् विज्ञाय एकवारं परिहारः भवति चेदपि पुनः ततः प्राब्लं भवति इति सम्यक् ज्ञात्वा यथा केचन जनाः व्यायामं कुर्वन्ति एक्ससैस् कुर्वन्ति धावन्ति सर्वं कुर्वन्ति किञ्चित् कालं कुर्वन्ति किञ्चित् अनन्तरं त्यजन्ति चेत् डैनिङ्ग् टेबल् एव उदरं बृहत् अथवा तत्र गच्छति अत्र गच्छति नेचुरोपति कोर्स् होमियोपति नेचुरोपति सर्वत्र गत्वा पुनः किमपि खादति चेत् शुगर् आगच्छति त्यजति चेत् पुनः प्रारम्भः भवति वन् स्ट्रोक् प्राब्लम् सोल्यूशन् इति कुत्रापि नास्ति कुत्रापि न दृश्यते उपरि गच्छति अधः आगच्छति अतएव एतस्य नाम संसारः सम्यक् सरति इति संसारः जलप्रवाहः इव निरन्तरं प्रवहति पूर्णं समाप्तं इति उपवेष्टुमपि न शक्यते अतः अकृतः कृतेन अकृतः पूर्णः पूर्णत्वम् इति यदस्ति तत् कृतेन कार्येण प्राप्तुं बै डूयिङ्ग् ऐ केनाट् अटैन् इट् बै डूयिङ्ग् इति सम्यक् विज्ञाय सम्यक् ज्ञात्वा गुरुं शिष्यः शरणं गच्छति प्रणिपातपुरःसरं यदा सः शिष्यः गुरोः समीपं गत्वा
आत्मसमर्पणं करोति सः शिष्यः सः मुमुक्षुः कथं पश्यति गुरुं गुरुं कथं पश्यति गुरुः किञ्चित् डिफरेंट एव किञ्चित् विचित्रः एव पक्वः यः मुमुक्षुः सः जानाति लोके एव ईदृशः जनः पूर्वं मया न दृष्टः तादृश एक अपूर्व व्यक्तिः अस्ति पश्यामः चेत् कथमस्ति इति वदति प्रसन्नम् उदधिं यथा हि इस् एण्टैर्ली डिफरेंट प्रसन्नः उदधिः समुद्रः इव तरङ्गरहितः समुद्रः इव शान्तः अस्ति सः स्वस्थता यथा प्रकोष्ठे सुगन्धवर्तिका ज्वालिता चेत् सुगन्धः सम्पूर्णतया व्याप्तः भवति तथा एतं परितः शान्तिः व्याप्ता अस्ति स्वस्थता एतस्य दर्शनेन एव भवति वसन्तवत् लोकहितं चरन्तः भवति इदानीमपि वसन्तकालः वसन्तनवरात्रसमयः वसन्तकाले किं भवति सर्वत्र वातावरणं बहु सुन्दरं भवति पुष्पाणि सर्वत्र विकसितानि भवन्ति एवमेव एतेषां ज्ञानिनां सन्निधौ अस्माकं हृदयकुसुमं हृदयपुष्पं विकसति केवलं बहिः पुष्पविकासः न हृदये पुष्पविकासः भवति अतः तादृशस्य गुरोः विषये ज्ञातुम् ईश्वरः शिष्याय तद् इन्ट्यूशन् ददाति तस्य नाम एव अनुग्रहः अनुग्रहः अनुग्रहशक्तिः ललितासहस्रनामस्तोत्रे देव्याः एक नाम अस्ति पञ्चकृत्यपरायणा सृष्टि स्थिति संहार तिरोधान अनुग्रहाः इति वदति अनुग्रहः इति एक शक्तिः अस्ति एकं ज्ञानिनं दृष्ट्वा कथं जानाति स एव अनुग्रहः कथम् एषः ज्ञानी एषः गुरुः इति कथं जानाति कथं जानीमः एकं ज्ञानिनं कथम् अवगन्तुं शक्नुमः एषः ज्ञानी बहुना मनसि सन्देहः अभवत् एषः ज्ञानी वा ज्ञानी इत्युक्ते तस्य किञ्चित् निर्दिष्ट स्वरूपं भवति वा दीर्घश्मश्रुः अस्ति चेत् ज्ञानी वा दण्डकमण्डलादिकं धरति चेत् सः ज्ञानी भवति वा काषाय धारणं करोति चेत् सः ज्ञानी वा तुलसीमाला रुद्राक्षमालादि धारणं करोति चेत् सः ज्ञानी वा एतस्य अन्वयव्यतिरेकं दृष्ट्वा कृत्वा अस्माभिः द्रष्टव्यम् ज्ञानी इत्युक्ते सः बहूनां बहुविधधारणाः सन्ति युवा स्यात् सः युवकः स्यात् आङ्ग्लभाषया सः प्रवचनं कुर्यात् तादृशः चेत् सः ज्ञानी अथवा सम्यक् संस्कृतं जानीयात् संस्कृतपण्डितः स्यात् कथं जानीमः एषः ज्ञानी इति भवान् मुमुक्षुः अस्ति चेत् भवान् ज्ञानिनं जानाति तावदेव अन्ये जानन्ति वा न वा किन्तु यदि वयम् अस्माकम् अन्तः तत् मुमुक्षुत्वम् अस्ति वयं ज्ञातुं शक्नुमः अन्यः लोकः ज्ञातुं न शक्नोति भवान् यस्य अन्वेषणं करोति तं भवान् गुरौ ज्ञानिनि भवान् पश्यति ज्ञानिषु तत् पश्यति वास्तविकतया तर्हि विषयः गुरोः विषयः न मुमुक्षोः विषयः साधकस्य विषयः मुमुक्षुः कः मुमुक्षुः किम् अन्विष्यति वास्तविकतया मुमुक्षोः कृते किम् आवश्यकं व्यतिरेकं कृत्वा द्रष्टव्यं व्यतिरेकः इत्युक्ते न न न इति नेगटिव् कृत्वा द्रष्टव्यम् सः पवर् इच्छति वा सः किमपि न इच्छति एकः युवकः वेदान्तं पठितवान् किमर्थं पठितवान् इति पृष्टे सः उक्तवान् वेदान्तं पठित्वा US गत्वा स्वामिविवेकानन्दः इव स्वामिविवेकानन्दः यथा तत्र गत्वा भाषणं कृतवान् तथा मयापि लेक्चर् दातव्यम् लेक्चर् दातुं वेदान्तपठनं न तदर्थं भवान् अन्यत् किमपि कर्तुं शक्नोति
अतः प्रथमं अस्माकं कृते किम् आवश्यकं मुमुक्षोः कृते किम् आवश्यकम् अतेव वदति नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन एषः आत्मा यम् वृणोति यमे वैष वृणुते तेन लभ्यः एकः विचित्रः मन्त्रः आत्मा मुमुक्षुं चिनोति आत्मा चयनं करोति मुमुक्षोः टु हिम द आत्मा रिवील्स इट्स सेल्फ तस्यैष आत्मा विवृणुते तनुं स्वाम् इति उपनिषत् वदति इत्युक्ते वयं किं कर्तुं शक्नुमः आत्मा वृणोति इत्युक्ते लाटरी इव वर्णं करोति वा वयं किं कर्तुं शक्नुमः साधकः वदति मम भगवान् आवश्यकः मम ईश्वरः आवश्यकः एषः साधकः वृणुते एष साधकः वृणुते इति भगवत्पादः भाष्ये वदति साधकस्य कृते किम् आवश्यकम् साधकस्य कृते सत्यम् आवश्यकम् तस्य विचारः तत् बहु शुद्धं भवेत् आवश्यकम् इत्यत्र अन्यत् किमपि मिक्स् न करणीयम् स्वस्मिन्नेव प्रष्टव्यम् एतत् सर्वं स्वस्मिन्नेव मया एतत् सर्वं प्रष्टव्यम् किमपि फैसिनेशन् अस्ति वा आवश्यकम् इत्युक्ते किम् What do you mean by आवश्यकम् शान्तिः आवश्यकी स्वस्थता आवश्यकी स्वतन्त्रता आवश्यकी तदेव चरमम् अस्ति तदेव परमम् अस्ति तदेव मुमुक्षुत्वम् इति वदामः तदस्ति चेत् यथा पिपासा अस्ति चेत् एकः पिपासितः अस्ति मम कृते कोको कोला आवश्यकं मम कृते जूस् आवश्यकम् इति पृच्छति चेत् सः पिपासा न यः वास्तविकतया पिपासितः तस्य कृते शुद्धं तीर्थम् आवश्यकम् पिपासा इट् विल् आस्क् ओन्ली फार् वाटर् केवलं तीर्थं पृच्छति जलं पृच्छति तीर्थं यदि अन्तः गच्छति तर्हि महती स्वस्थता तस्य भवति इत्युक्ते यदा साधकाः एकं सोर्स् स्पेसिफै कुर्वन्ति सोर्स् स्पेसिफिकेशन् यदा भवति तत्र महती शक्तिः महती शक्तिः अस्ति तद् वृथा न मम ज्ञानम् आवश्यकम् इति यदा स्फूर्तिः जागृता भवति तद् फ्लेम् तद् ज्योतिः यदा अन्तः जागृतं भवति तदा तदन्यत् किमपि न पृच्छति तद् अतीवशुद्धं विमलम् एकमेव ज्योतिः अन्यत् किमपि न इच्छति तदेव तीव्रं मुमुक्षुत्वम् अत्यन्तं पवित्रं मुमुक्षुत्वम् इत्युक्ते नान्यत् किमपि पृच्छति इति तदेव मुमुक्षुत्वं भवते ज्ञानं दातुं समर्थं भवति स एव गुरुः ज्ञानम् इत्युक्ते शान्तिः ज्ञानम् इत्युक्ते आत्मा ज्ञानम् इत्युक्ते निवृत्तिः निवृत्तिं यदा पृच्छति तत्र अन्यत् किमपि क्लेम् न भवति लोके किमपि साधयितुं स्पर्धार्थम् अहं नास्मि वयं तन्निमित्तं वयं न भवामः तादृशी सा पिपासा यदा अन्तः साधकस्य अन्तः भवति जागृता तिष्ठति तत् फोर्स् सा शक्तिः किं करोति इत्युक्ते तादृशान् महात्मानः यदा वयं पश्यामः
तदा इंट्यूटिवली यू विल रिकॉग्नाइज भवान अवगच्छति केशः मम गुरुः इत्यपि वयं न अवगच्छामः एषः आत्मा अस्ति एतत् ब्रह्म स्वरूपम् इत्येव वयं पश्यामः गुरुं तादृशरीत्या एतादृश एक पवित्र सम्बन्ध कनेक्शन गुरुः शिष्यः इत्यस्य सम्बन्धस्य पृष्ठतः विद्यमान एतादृशी एका ज्ञानपिपासा या मुमुक्षोः अन्तः तथैव गुरोः सान्निध्यम् एतत् उभयमपि तत्र सम्मिश्रितं कार्यं करोति एतत् आत्मस्वरूपम् इत्येव वयम् अवगच्छामः एषः मम गुरुः एषः ऋषिः एषः सन्न्यासी इत्यपि वयं न अवगच्छामः अत्र परब्रह्मस्वरूपम् उपविशति पूर्णं वस्तु चैतन्यस्वरूपं घनीभूतं चैतन्यम् एकम् अस्ति इति वयम् अवगच्छामः यदा नरेन्द्रनाथदत्तः रामकृष्णपरमहंसं दृष्टवान् प्रथमं सः तं नावगतवान् सः अवगन्तुं न शक्तः एषः कः कश्चित् पक्किरि भिक्षुकः इव अस्ति उन्मत्तः इव प्रलपति मां दृष्ट्वा एषः नारायणः इति वदन्नस्ति सः अवगन्तुं न शक्तवान् किन्तु अग्रे सः गायति रामकृष्णस्य विषये गायति नररूपधरः अस्ति भवान् चैतन्यघनः अस्ति भवान् लोकस्य उद्धाराय अवतारं कृत्वा आगतमेकं स्वरूपम् अस्ति भवतः स्वरूपमिति नरेन्द्रः स्वामी विवेकानन्दः यदा अभवत् तदा सः अवगतवान् अतः गुरुमपि तादृशमेव अवगन्तुं शक्नुमः एषः आत्मा आगतः अस्ति इत्येव अवगच्छति मम अन्तः विद्यमानं यत् चैतन्यं तदेव बहिः दृश्यते अन्तर्बहिः पूरुषकालरूपैः आचार्य चैत्यवपुषा स्वगतिं व्यनक्ति बहिः आचार्यरूपेण अन्तः चैतन्यरूपेण द्वयमपि समानमेव अन्तः इत्यपि सः अवगच्छति एतत् सर्वं शृणुमः चेत् अस्माकं मनसि भवति एषा का भाषा फ्रेञ्च् भाषा वा अन्या कापि भाषा वा एषा अलौकिक एका भाषा अलौकिकस्थलम् एतत् अलौकिकी साधना अपेक्षिता भवति तादृशगुरु शिष्यस्य पवित्रसम्बन्धस्य अवगमनार्थम् एतं विषयं वयम् अवगच्छामः चेत् प्रथमस्य श्लोकस्य भावं वयम् अवगन्तुं शक्नुमः श्रीशङ्करः यदा गोविन्दभगवत्पादाचार्यं दृष्ट्वा स्तुतिं कृतवान् तदा नर्मदानद्याः तीरे ओंकारेश्वरे विद्यमानाय गुरवे नमः इति न स्तुतिं कृतवान् अथवा गौडपादाचार्यस्य शिष्याय गोविन्दभगवत्पादाचार्याय नमः इति न उक्तवान् अथवा मम रक्षणाय आगताय गुरवे नमः इति न उक्तवान् सर्ववेदान्तसिद्धान्तगोचरम् इति सः सर्ववेदान्तसिद्धान्तैः गोचरः सः अपूर्वमूर्तिः अस्ति रमणाश्रमे नवरात्रसमये एकदा वेदान्तपुस्तकानि एकत्र संस्थापितवन्तः रमणभगवान् समीपे उपविष्टः अस्ति रमणभगवतः एकः शिष्यः मुरुगनार् इति आसीत् सः अतीवप्रसिद्धः तमिळ् कविः सः एतद्दृश्यं दृष्ट्वा एकां कवितां लिखितवान् तमिळ्भाषायां तस्याः कवितायाः एषः सारः इक्षुदण्डं स्वीकृत्य इक्षुरसं निष्कास्य तेन इक्षुरसेन घनीभूतेन सता यदि काचित् मूर्तिः भवति सा एकपार्श्वे उपविशति तस्य समीपे
निष्पीडनानन्तरम् अवशिष्टानाम् इक्षुदण्डानाम् अवशेषाः वेदान्तपुस्तकरूपेण सन्ति इति मुरुगनार् रमणभगवतः वेदान्तपुस्तकानां तुलनां कुर्वन् कवितां रचितवान्। इक्षुरसयुक्तमूर्तिः अस्ति रमणभगवान्। तादृशरूपेण शिष्यस्य तत् दर्शनं गुरोः विषये सः वेदस्वरूपः उपनिषत् प्रतिपाद्यं यत् ब्रह्म वस्तु अस्ति तदेव तत्र प्रकाशति। उपनिषत् उपनिषदः यत् ब्रह्म इति वदन्ति तदेव गुरुरूपेण मिस्टीरियस्लि वयम् अवगच्छामः। ब्रह्म इत्युक्ते सगुणब्रह्म आकारयुक्त ब्रह्म किं कः गुरुः एव। आकारयुक्तं ब्रह्म गुरुः। अतः ये साक्षात्कारं प्राप्तवन्तः तेषां कृते कदाचित् ईश्वरः एव, किन्तु भेदः कदाचित् कुत्र इत्युक्ते केचन महापुरुषाः ईश्वरमपि गुरुं मन्यन्ते, अतः कदाचित् कन्फ्यूशन् भवति। अरुणगिरिनाथः वदति त्रिपुगल् मध्ये जपमालैतन्द सद्गुरुनाथः इति, सुब्रह्मण्यं दृष्ट्वा सः सद्गुरुनाथः इति वदति। यानो येन याण्ड इडं तानो पुरुलावद् षण्मुगनि आट्कोड्डवन् इत्येव सः ईश्वरमपि पश्यति। रमणभगवान् अपि अरुणाचलेश्वरे एव आसीत्। अरुणाचलः शिवः एव तस्य गुरुः, शिवः एव तस्य गुरुः इत्युक्ते सः कदापि सर्वाणि शिवमन्दिराणि न गतवान्। सः चिदम्बरं मन्दिरं न गतवान्, तव त्रिवाणेकावल् न गतवान्, सः तत्रैव आसीत्। सः कदापि बहिर्न गतवान्। सः तु शिवभक्तः इति वदामः चेत् तेन सर्वाणि शिवमन्दिराणि गन्तव्यानि आसन्। गुरु उरुवाय् ओळिर् अरुणाचल इति अरुणाचलं दृष्ट्वा सः वदति भवानेव गुरुरूपेण गुरुमूर्तं गुरुस्वरूपेण फार्म्लेस् बीन् रिवील् क्षयति। तादृशं बाह्यं रूपं किं करोति? तम् अन्तः प्रेषयति। अतः तादृशाः ये महापुरुषाः तेषां कृते एकमेव प्राप् किं भवति? तेषां कृते एकः एव आश्रयः कः भवति? सः साधकः किं करोति इत्युक्ते यद् वस्तु गृहीत्वा सः अन्तः गतवान् तदेव वस्तु आश्रित्य सः स्वस्य अवशिष्टं जीवनमपि सः तदेव तस्य आश्रयः भवति। सः गुरुः, एष एव मम गुरुः इति सः तिष्ठति। तावदेव यथा मीरायाः कृते कृष्णः तस्मिन् रूपे ताम् आक्रान्तवान्, प्रपत्तिं दत्तवान्, रुचिं दत्तवान्। रूपं तावदेव, किन्तु विद्यमानं चैतन्यं समानं चैतन्यमेव। अनन्तरं किं कुर्वन्ति? अनन्तरम् उपदेक्ष्यन्ति ते ज्ञानं, ज्ञानिनः तत्त्वदर्शिनः। अनन्तरं भवानेव भवान् तदेव रूपम् इत्यपि बोधयति। सम्प्रदायरूपेण ते ज्ञानिनः उपदेशं कुर्वन्ति इत्युक्ते भवानेव तत्स्वरूपम् इति यदा महावाक्यस्य श्रवणं केचन जनाः कुर्वन्ति ते तदा एव गृहीत्वा तत्र तिष्ठन्ति। आवृत्तिः असकृदुपदेशात् इति ब्रह्मसूत्रस्य भाष्यस्य विवरणसमये शङ्कराचार्यः एतं विषयं प्रतिपादयति। केचन जनाः सकृत् श्रवणेनैव एतद् ग्रहीतुं शक्नुवन्ति, किन्तु सर्वे तथा ग्रहीतुं न शक्नुवन्ति। केषाञ्चित् पुनः पुनः उपदेशः करणीयः भवति। मन्दं मन्दं तेषाम् अज्ञानं निवारणीयं, नो चेत् न गृह्णन्ति। विरलाः एव एतत् ग्रहीतुं
शक्नुवन्ति तदेव वदति श्रुतेः शतगुणं विद्यात् मननं मननादपि निदिध्यासनं लक्षगुणम् अनन्तं निर्विकल्पकम् श्रुतेः शतगुणं विद्यात् मननं श्रुत्वा शतवारं तस्य मननं करणीयं मननानन्तरं लक्षगुणम् अनन्तं अनन्तकं निदिध्यासनम् इति तावद्वारं निर्विकल्प स्थान प्राप्ति पर्यन्तं एतस्य साधकस्य स्वस्थता भवतः यथा लोके सर्वाणि कार्याणि कर्तुं प्रोसेस् अस्ति सिस्टम् अस्ति तद्वदेव निवृत्ति मार्गेपि विड्रायल मार्गेपि एतत् वयम् एकं प्रोसेस् दद्मः तस्य नाम एव प्रकरणग्रन्थः इति वयं वदामः तद्वदेव एतदपि ग्रहीतव्यम् अतः गोविन्दभगवत्पादाचार्याणां समीपं शङ्कराचार्यः वर्षत्रयं स्थितवान् अष्टमे वयसि कालटीतः प्रस्थाय शङ्कराचार्यः तावद्दूरं पादाभ्यां गत्वा स्थितवान् चिन्तयतु अष्टमे वयसि अशीतिवयसि अपि बहवः जनाः भजगोविन्दं सदृशम् एकं पुस्तकं स्वीकुर्वन्ति चेत् वदन्ति तत् बहु कठिनमस्ति इति अशीति वयसि अपि इट्स् टू अब्स्ट्राक्ट् इति वदन्ति एतद् अवगमनयोग्यमेव नास्ति इति वयं वदामः किन्तु अष्टमे वयसि शङ्करः तादृशमुमुक्षुः भूत्वा अग्रे गतवान् सप्तति अशीति वयसि अपि लैप्टाप् गृहीत्वा ECG यन्त्रमिव किमपि एकं गच्छत् भवति शेर् मार्केट् दृष्ट्वा उपविशन्ति तत्सर्वम् अवगन्तुं कष्टं नास्ति किन्तु एतत् सर्वं पठतु जानातु इत्युक्ते तेन ज्ञातुं शक्नुवन्ति अदेव शङ्करः भजगोविन्दे लिखितवान् तदपि न मुञ्चति आशा पिण्डम् अर्थम् अनर्थं भावय नित्यम् इति शङ्करः गीतवान् इत्युक्ते तत् फोर्स् पश्यतु एतत् एषः इतिहासः केवलं फिक्षन् कथा न श्रीशङ्कराचार्यस्य कानिचित् कार्याणि नाङ्गीकुर्वन्ति चेदपि एतत् सर्वे अङ्गीकुर्वन्ति अष्टमे वयसि सः प्रस्थाय गतवान् वस्तुतया अस्माभिः तत्रैव असूया करणीय एवं किमर्थं वदति इत्युक्ते सः अष्टमे वयसि गतवान् मम अशीति वयसि श्मशानगमनात् पूर्वं वा एतत् ज्ञानं किञ्चित् वा भवतु इति अस्माभिः तत्रैव वैराग्यं प्राप्तव्यं यद् प्रह्लादः गर्भे प्राप्तवान् तत् न्यूनातिन्यूनं श्मशानगमनपूर्वं वा वयं प्राप्नुमः इत्येतदर्थम् एवं शङ्कराचार्यस्य चित्रीकरणं कृतं स्यात् अतः शङ्करः गोविन्दभगवत्पादाचार्यस्य विषये वदति मम गुरुः अगोचरः आत्मस्वरूपमेव अहं तं पश्यामि शारीरिकरूपेण तेन सह मम नैकट्यं सम्बन्धः फिसिकलि ऐ वास् नाट् रिलेटिङ्ग् टु हिम् तदा एव ज्ञातुं शक्यते फिसिकलि सम्बन्धः भवति चेत् तस्य पूर्ण अवगमनं न भवति देवहूतिः भागवते स्वपुत्रं कपिलभगवन्तं वदति भवान् मह्यं ज्ञानोपदेशं करोतु मां मुक्तां करोतु इति माता पुत्रं प्रार्थयते तदा सा वदति भवान् मम पुत्रः इति अहं न पश्यामि भवान् मम रक्षकः गुरुः इति अहं पश्यामि यावत् पर्यन्तं सः सम्बन्धः न भवति तावत् पर्यन्तम् एतत् ज्ञानं प्रकाशितं न भवति शारीरिकसम्बन्धः यदा दृश्यते तदा अहम् एकः व्यक्तिः मम पुरतः सः गुरुः अपरव्यक्तिः इत्येव तिष्ठति तत्र एतत् अपौरुषेयम् इम्पर्सनल् ज्ञानं प्राप्तुं न शक्यते तदा एव तादृशभावः यदा भवति तदा एव तमिळ्मध्ये एकः शब्दः अस्ति अडक्कम् अन्यभाषासु संस्कृते एतत् कथं वक्तव्यम् इति न ज्ञायते
திருக்குறள் மதிய வருது, அடக்கம் அமரருள் உயிக்கும், அடங்காமை ஆரிருள் உயித்துவிடும். வினயா இது வக்தும் சக்கியதே, கிந்து அடக்கம் இது சப்தசிய சமானம் சப்தம் வக்தும் ந சக்கமா, தாதிருஷ ஏகம் அஹம் கிமபி ந இது பாவஹ ததா ஏவ ஜாக்ரிதஹ பிரஜ்வலன் திஷ்டதி. ஏதாதிருஷ ஏக பாவம் ஸ்வீகிருத்திய சங்கராச்சாரியஹ ஸ்வகுரும் கோவிந்த பகவத் பாதம், கோவிந்தம் பரமானந்தம், ஆனந்தோ பிரம்மே திவ்யஜானாத். சாமான்ய ஆனந்தஹன பரமானந்த, ஆனந்த இத்துக்கு பிரம்மஸ்வரூபமேவ, ததபி கேவலம் பிந்து பிந்து ரூபேண ந லகு லகு பிந்து கணாஹன யம் அனுபவம் வயம் சுஷுப்தௌ ப்ராப்னுமஹ. சுஷுப்தௌ வ்யக்தித்வ போதம் வினா யதா வயம் சுகம் அனுபவாம. அனுபோக்திர ரஹிதஸ்ய ஆத்ம சுகஸ்ய அவகமனம் சுஷுப்தௌ யதா பவதி. தத்ர லோகஹ நாஸ்தி, சரீரம் நாஸ்தி, மம மனஹ நாஸ்தி, புத்தேஹ காரியம் ந கரோதி. அன்யத்ர சர்வத்ர சுகம் அனுபோக்தும் மம வ்யக்தித்வம் ஆவஶ்யகம், கிந்து சுஷுப்தௌ நித்ராயாம் தத் கிமபி வினா சுகம் வயம் அனுபவாமஹ. தத் கதம் ஜானீமஹ, யதா நித்ராதஹ உத்திஷ்டதி சுகமஹம் அஸ்வாப்ஸம் இத்யேவ அனுபவாமஹ. புனஹ தத்ரைவ கந்தும் வயம் சர்வே இச்சாமஹ, தாம் ஸ்திதிம் ப்ராப்துமேவ புனஹ வயம் தத்ரைவ கந்தும் இச்சாம் குர்மஹ. தாதிருஷம் ஏகம் ஸ்வரூபம் மம குருஹு, அலௌகிகம் ஆனந்தம் ஆனந்ததாயகம் ஏகம் தஸ்ய ரூபம் இதி அவகமனம், ஆத்மா இதி அவகமனம், ததேவ ஆத்மா, ததேவ ஆத்மஸ்வரூபம், ததேவ ஈஸ்வரோ குருராத்மேதி மூர்த்திபேத விபாகினே வியோமவத் வியாப்த தேஹாய தட்சிணாமூர்த்தயே நமஹ. ஈஸ்வரஹ குருஹ ஆத்மா ஏதத் த்ரயமபி சமானமே, ஈஸ்வரஹ பிரதம புருஷே, குருஹ மத்யம புருஷே, ஆத்மா உத்தம புருஷே, த்ரயமபி சமானமேவ, தாதிருஷமேவ ஏதத் ஸ்வரூபம் இதி அவகத்ய அஹம் திஷ்டாமி சாதகஹ. சத்குரும் சத்வஸ்து பிரகாசகஹ குருஹ, அதேவ சஹ சத்குரு சத்குருஹ. சந்திரசேகர பாரதி சுவாமினஹ விவேக சூடாமணி பாஷ்ய லிகந்தி சத்வஸ்து பிரகாசகஹ சஹ. தர்ஹி அசத்வஸ்து அசத்குருஹ அபி பவதி வா இத்யுக்தே, சம்ஸ்கிருதே ஏகம் ஸ்லோகம் வதந்தி, குரவோ பஹவஸ் சந்தி சிஷ்ய வித்தாபஹாரகாஹ. பஹவஹ குரவஹ சந்தி லோகே, வஸ்துதே குருஹ கதம் பவேத், சிஷ்ய வித் தாபஹாரகாஹ தத் யோஜயித்வ வததி, சிஷ்ய வித்தாபஹாரகாஹ சிஷ்யஸ்ய வித்தம் ஹரந்தி இதி குரவஹ ஸ்யுஹ. பவான் கியத் டொனேஷன் ததாதி, பவத சமீபத கிம் கிம் பிராப்தும் சக்னோமி, பவத கிரஹம் அஹம் லிகித்வா ஸ்வீகர்த்தும் சக்னோமி வா இதி சிந்தயந்தி இதி குரவஹ ஸ்யுஹ. தேஷாம் மத்யே தமேகம் சங்கரம் வந்தே சிஷ்ய சந்தாபஹாரிணம். சிஷ்யஸ்ய யஹ சந்தாபஹ யத் துக்கம் அஸ்தி தத் துக்கம் நிவாரயித்தும் சமர்த்தம் தம் சங்கரம் அஹம் வந்தே தம் சத்குரும் நமாமி இதி அஸ்மின் பிரதமே ஸ்லோகே. வயம் பர்யாப்த மாத்திரேண விஸ்தரேண ஏதம் பிரதமம் ஸ்லோகம் திருஷ்டவந்தஹ. ஏகவாரம் பிரதமம் ஸ்லோகம் வயம் வதாமஹ. சர்வவேதாந்த சித்தாந்த கோசரம் தம கோசரம் கோவிந்தம் பரமானந்தம் சத்குரும் பிரணதோஸ்மி அஹம்.